दशकं 14 नारायणम् अखिलगुरु भगवन्नमस्ते सर्वत्र नामसङ्कीर्तनं गोविन्दा गोविन्दा समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्दमाख्यो द्रुहिणच्छायभवस्तदीयवाच धृतसर्गरसो निसर्गरम्यं भगवन्स्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्ब्रं विलसत्केलिसरोजपाणिपद्मं हसितोलसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुः शतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितधारदोपदिष्टः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादं न पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवमतेषु देवहूत्या शतवर्षमथप्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायता जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वमुपादिशन् जनन्ये कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गधौघात् नारायणम् अखिलगुरु भगवन्नमस्ते सर्वत्र नामसङ्कीर्तनं गोविन्दा गोविन्दा।